எல்லாம் வல்ல ஷண்முகரின் பேரன் ஸ்ரீ சுப்பிரமணிய நாம நாமாவணி உங்களுக்கு சமர்ப்பித்து பெருமைப்படுகிறது முழு நடிகாரிகள் ஸ்ரீனிவாசன் விஸ்வநாதன் வணக்கம் ஓம் ஸ்கந்தாய நமக ஓம் குகாய நமக ஓம் ஷண்முகாய நமக सदाय नमः ॐ प्रभवे नमः ॐ पिङ्गलाय नमः ॐ नमः ॐ शिगिवायिनाय नमः दविष्टभुजाय नमः ॐ दिविषनेत्राय नमः ॐ शक्तिदाराय नमः ॐ बिधिदासप्रवञ्चनाय नमः ॐ तारवासरसंहारिणे नमः शोबलविमर्तनाय नमः ॐ म्याय नमः ॐ परमत्याय नमः ॐ उन्मत्याय नमः ॐ सरसैन्यशर्काय नमः देवसेनापदये नमः ॐ परज्ञाय नमः ॐ कृपालवी नमः ॐ भक्तवक्षणाय नमः ॐ भूमासुदाय नमः ॐ सत् राय नमः ॐ कुमाराय नमः ॐ क्रौञ्जसदारणाय नमः ॐ शे्ये नमः ॐ अग्निजन्मने नमः ॐ विशागाय नमः ॐ सङ्गरात्मजाय नमः ॐ शिवस्वामिने नमः ॐ गणस्वामिने नमः ॐ सर्वस्वामिने नमः ॐ स्नादनाय नमः ॐ अनन्दशक्त्ये नमः क्षप्याय नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ गङ्गासदाय नमः ॐ चरोद्भूताय नमः ॐ मा नमः भागवात्मजाय नमः ॐ जरुम्बाय नमः ॐ प्रजुम्बाय नमः ॐ ॐजुम्बाय नमः ॐ कमलासनसंस्तुदाय नमः ॐ एकवर्णाय नमः ॐ तिविर्णाय नमः ॐ तिरिवर्णाय नमः ॐ शमणोराय नमः ॐ चतुर्वर्णाय नमः ॐ पञ्चवर्णाय नमः ॐ प्रजापदये नमः ॐ महिष्पदये नमः ॐ अग्निगर्भाय नमः ॐ समिगर्वाय नमः ॐ विश्वरेदशी नमः सारारिग्ने नमः ॐ गिरिपर्णाय नमः ॐ सुभगाराय नमः ॐ वासवाय नमः ॐ बड्वेषप्रि नमः शने नमः ॐ गभस्तिने नमः ॐ गभीनाय नमः ॐ चन्द्रवर्णाय नमः ॐ कलाचराय नमः ॐ मायाधराय नमः ॐ महामायिनी नमः ॐ कैवल्याय नमः ॐ सङ्गरिषदाय नमः ॐ विश्वयोनये नमः मम यात्मने नमः ॐ तेजानिदये नमः ॐ मनमायाय नमः ॐ परमेष्ठिने नमः ॐ परब्राह्मणे नमः र्वाय नमः ॐ गिरस्तसदाय नमः ॐ मुळिन्दकन्याभट्सरे नमः ॐ महासारसरप्रदये महा नमः ॐ माचिदागिरतात्रे नमः चोरागण्याय नमः ॐ रोगनाशनाय नमः ॐ आनन्दमूर्तये नमः ॐ आनन्दाय नमः ॐ श्रिखण्डिकृदखेदनाय नमः डम्बाय नमः ॐ परमडंबाय नमः ॐ महाडम्बाय नमः ॐ वर्षागये नमः ॐ देहाय नमः रणादिदविग्रहाय नमः ॐ मनीश्वराय नमः ॐ अमृद्धाय नमः इन्दरे नमः ॐ वीरग्नाय नमः ॐ रक्तच्यामकलाय नमः ॐ मिरे नमः ॐ सुब्रह्मण्याय नमः हाय ॐ ब्राम्याय नमः ॐ ब्रामप्रियाय नमः ॐ वंशवृत्तिकराय नमः ॐ वेदवेदात्याखत्याय नमः ॐ